इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी कोविड महामार्याः प्रतिसंघर्षे आवश्यक मानव संसाधनानां आवश्यकतायाः समीक्षां कृतवान्। केन्द्र प्रशासनेन कोरोना संबंधी चिकित्सा सामग्रीणां आयातेषु IGST अपसारणस्य निर्णयः विहितः। शिक्षा मन्त्रालयेन केन्द्रीय वित्त पोषित संस्थाः अस्मिन् मासे निर्धारित सर्वाः भौतिक परीक्षाः स्थगिताः कर्तुं कथिताः। पुद्दुचेर्यां प्रथमं तावद् भाजपा दलं प्रशासने सम्मिलितो भविष्यति। तमिलनाडौ नेतॄणां चयनमुद्दिश्य DMK दलस्य नवनिर्वाचित विधायकानां मन्त्रणा। बिहारे समेधमानं कोरोना संक्रमणं नियन्तुं श्वः आरभ्य अस्य मासस्य पञ्चदशमीं यावत् राज्यपिधानस्य निर्णयः। अपि च BCCI इति क्रिकेट मण्डलेन IPL क्रीडा अनिश्चित कालाय स्थगिता। प्रियाः श्रोतारः, कोविड 19 संक्रमणे वृद्धिः पुनर्जायते। एतदर्थं निवेद्यते यत् असावधानतां मा व्यवहरन्तु। सममेव 18 वर्षतो वयोधिकैः सर्वैः जनैः सूच्यौषधं स्वीकरणीयम्। भवन्तः भवत्यश्च सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखनासिका वरकं सन्धारयन्तु, दैहिक दौर्यं परिपालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधम् अपि समवधानता अपि। प्रधानमंत्री देशे कोविड महामार्याः काले ह्यः आवश्यक मानव संसाधनानां आवश्यकतानां समीक्षाम् अकरोत्। अस्मिन् सम्मेलने नैके महत्वपूर्ण निर्णयाः स्वीकृताः। एतदनुसारं कोविड रोगिणाम् उपचाराय आवश्यक चिकित्सा कर्मिणाम् उपलब्धतायां महत्वपूर्णा वृद्धिः भविष्यति। राष्ट्रीय पात्रता परीक्षा, प्रवेश परीक्षा NEET इति तथा च स्नातकोत्तर परीक्षाः चतुर्भ्यः मासेभ्यः स्थगिताः। एतेन निर्णयेन कोविड संबंधी कार्येभ्यः प्रशिक्षितानां चिकित्सकानां उपलब्धता सुनिश्चिता भविष्यति। इमाः परीक्षाः अगस्त मासस्य 31 दिनांकात् प्राक् न भविष्यन्ति। परीक्षाणां तिथीनां घोषणानन्तरं विद्यार्थिभ्यः सज्जतायै न्यूनातिन्यूनं मासस्य समयः प्रदास्यते। MBBS अन्तिम वर्षस्य विद्यार्थिनां सेवानां उपयोगः दूरभाष परामर्शेन समं संक्रमणस्य अल्पलक्षणानां चिकित्सानां निरीक्षण संबंध सेवानां करिष्यते। केन्द्र प्रशासनेन एकः महत्वपूर्णः निर्णयः विहितः। रेमडेसिविर सूच्यौषधं, API इति चिकित्सा ऑक्सीजनम्, ऑक्सीजन संरक्षकाणि, क्रायोजेनिक भण्डारकाणि, कोविड सूच्यौषधैः सहितानां चिकित्सा सामग्रीणां आयातेषु अन्ताराष्ट्रिय वस्तु सेवा करः न स्वीकरिष्यते। एतेषां वस्तूनां वितरणाय इयं च्युतिः जून मासस्य 30 दिनांकं यावत् भविष्यति। एतस्मात् पूर्वं केन्द्र प्रशासनेन एतासां चिकित्सा सामग्रीणां उपरि स्वास्थ्य उपकरः अपसारितः। अनया च्युत्या चिकित्सा सामग्रीणां आयातं विना अन्ताराष्ट्रिय वस्तु सेवाकरदानेन भविष्यति। राज्यसर्वकाराः आयातकेभ्यः एताः सुविधाः दातुं प्राधिकरणं नियोक्तुं कथिताः सन्ति। शिक्षामन्त्रालयेन सर्वाः केन्द्रीय वित्तपोषित संस्थाः कोविड संक्रमणं निधाय अस्मिन् मासे निर्धारित सर्वाः भौतिक परीक्षाः स्थगिताः कर्तुं कथिताः। उच्चशिक्षा सचिवः अमित खरे संस्थानां प्रमुखेभ्यः लिखिते पत्रे सर्वान् भौतिक परीक्षाः स्थगितुं कथितवान्। ऑनलाइन परीक्षाः निर्धारित कार्यक्रमानुसारं भविष्यन्ति। पत्रे इदमपि कथितम् अस्ति यत् जून मासस्य प्रथमे सप्ताहे अस्य निर्णयस्य समीक्षा करिष्यते। सर्वाः संस्थाः अर्ह जनान् सूच्यौषधीकरणाय प्रोत्साहितान् कुर्युः, तथा च अस्मिन् सम्बन्धे यथा सम्भवं साहाय्यम् उपलब्धं कारयिष्यते। केन्द्रशासिते प्रदेशे पुद्दुचेरी नगरे भारतीय जनता पार्टीति दलस्य प्रभारी
निर्मल कुमारः सुराणा प्रत्यपादयत् यत् दलं समन्वित प्रशासनस्य सहभागः भविष्यति। पुद्दुचेर्यां प्रथमं तावत् भारतीय जनता पार्टीति दलं प्रशासने सम्मिलितो भविष्यति। अवधेयं यत् पुद्दुचेर्यां एनडीए दलेन 30 सदस्यानां विधानसभायां बहुमतम् अधिगतम् अस्ति। एनआर कांग्रेस दलेन 10 आसनानि जितानि, भाजपा दलेन च 6 आसनानि प्राप्तानि सन्ति। अपरत्र तमिलनाडौ डीएमके दलं नवनिर्वाचितानां विधायकानां मन्त्रणां करिष्यति। दलप्रमुखस्य एमके स्टालिन इत्यस्य चयनं विधायक दल नेतृत्वेन भविष्यति। तमिलनाडौ विधानसभायाः 34-200 आसनेषु मतदानं विहितम्, यत्र डीएमके नेतृत्वयुतेन लोकतांत्रिक प्रगतिशील गठबंधनेन 59-100 आसनानि जितानि। तत्रैव एआईडीएमके दलेन नेतृत्वयुतेन राष्ट्रीय जनतांत्रिक गठबंधनेन 75 आसनानि अधिगतानि सन्ति। संस्कृत वार्ताः इदानीं आकाशवाणीतः प्रसार्यन्ते। सममेव कार्यक्रमोयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च newsonair चलदूरभाषीय तन्त्रांशे उपलब्धो भविष्यति। बिहारे प्रशासनेन राज्ये समेधमानं कोरोना प्रकरणम् आलक्ष्य श्वः आरभ्य अस्य मासस्य 15 दिनांकं यावत् राज्यपिधानस्य निर्णयः कृतः अस्ति। मुख्यमंत्री ट्वीट संदेशे अब्रवीत् यत् मन्त्रिभिः अधिकारिभिश्च समं विहिते उपवेशने अयं निर्णयः विहितः। राज्यपिधानकाले टीकाकरण केन्द्राणि बैंक आवश्यक सेवाश्च यथावत् प्रवर्तयिष्यन्ते। दिशानिर्देशानुसारं प्राशासनिक कार्यालयाः, सार्वजनिक निगमाः, सकलानि निजी व्यापारिक प्रतिष्ठानानि पिहितानि स्थास्यन्ति। आवश्यक वस्तूनां हट्टकानि प्रातः 7-9 यावत् उद्घाटयिष्यन्ते। विवाह समारोहेषु केवलं 50 जनानाम् उपस्थितिः अनुमतास्ति। अन्तिम संस्कारे च 20 जनाः एव सम्मिलिताः भविष्यन्ति। विदेशमंत्री एस जयशंकरः गतदिने अमेरिकायाः विदेशमन्त्रिणा एंटनी ब्लिंकेन समं मन्त्रणां कृतवान्। लंदन नगरे प्रवर्तमानात् G7 विदेशमन्त्रिणाम् उपवेशनात् पृथक् इयं मन्त्रणा आचरिता। नेतृभ्यां कोरोना विषयकं समाह्वानम् आधृत्य व्यापक विचार विमर्शो साधितः। अत्रांतरे सूच्यौषधस्य उत्पादन क्षमता आपूर्ति श्रृंखलायाश्च विस्तारे विशेषरूपेण चर्चा सम्पन्ना। एतदतिरिच्य हिन्द प्रशान्त क्षेत्रे जलवायु परिवर्तने म्यांमार प्रकरणे चापि विमर्शः विहितः। डॉक्टर जयशंकरेण कथितं यत् अस्यां दुष्करस्थितौ अमेरिका देशेन भारताय ऑक्सीजन रेमडिविजर इत्यादीनां चिकित्सा सौविध्यानां आपूर्तिः कृता। एतदर्थं भारतपक्षतः अमेरिकां प्रति धन्यवादं व्याहरामि। अवधेयं यत् डॉक्टर जयशंकरः G7 विदेशमन्त्रिणाम् उपवेशने सहभागाय 4-दिवसव्यापिन्यै यात्रायै गतदिने लंदनं गतवान् आसीत्। BCCI इति क्रिकेट मण्डलेन IPL क्रीडा अनिश्चितकालाय स्थगिता। क्रीडक चतुष्टयं कोरोना संक्रमितं जातम् इति ध्यात्वा एषः निर्णयः विहितः। क्रिकेट क्रीडकेषु कोरोना संक्रमणस्य प्रकोपं निध्याय प्रवर्तमानायाः IPL क्रिकेट प्रतियोगितायाः स्थगनस्य उद्घोषणा कृता अस्ति। IPL कार्यकारी परिषद अथ भारतीय क्रिकेट कंट्रोल बोर्ड इति मण्डलेन आपदुपवेशने समाचरिते सर्वसम्मत्या निर्णयोऽयं विहितः। एकस्मिन् वक्तव्ये IPL प्रत्यपादयत् यत् क्रीडकान् समेत्य सर्वेषां पक्षाणां हितं ध्यात्वा अयं निर्णयः कृतः अस्ति। अवधेयं यत् देशे महामार्याः द्वितीय तरंगानन्तरं IPL प्रतियोगितायाः आयोजनम् अवलम्ब्य आलोचना भवति स्म इति वार्ताः।